यस्येदन्धीराः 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 पुनन्ति कवयो पुनन्ति कवयो पुनन्ति कवयो पुनन्ति कवयो पुनन्ति कवयो पुनन्ति कवयो यस्येदन्धीराः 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 पुनन्ति कवयो ब्रह्माणमेतन्त्वा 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 वृणुत इन्दुम् वृणुत इन्दुम् वृणुत इन्दुम् वृणुत इन्दुम् वृणुत इन्दुम् वृणुत इन्दुम् ब्रह्माणमेतन्त्वा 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 वृणुत इन्दुम् यस्येदन्धीराः पुनन्ति कवयो यस्येदन्धीराः पुनन्ति कवयो यस्येदन्धीराः पुनन्ति कवयो यस्येदन्धीराः पुनन्ति कवयो ब्रह्माणमेतन्त्वा वृणुत इन्दुम् ब्रह्माणमेतन्त्वा वृणुत इन्दुम् यस्येदन्धीराः पुनन्ति कवयो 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 ब्रह्माणमेतन्त्वा वृणुत इन्दुम्
यस्येदन्धीराः पुनन्ति कवयो ब्रह्माणमेतन्त्वा वृणुत इन्दुम् यस्येदन्धीराः पुनन्ति कवयो ब्रह्माणमेतन्त्वा वृणुत इन्दुम् यस्येदन्धीराः पुनन्ति कवयो ब्रह्माणमेतन्त्वा वृणुत इन्दुम् यस्येदन्धीराः पुनन्ति कवयो ब्रह्माणमेतन्त्वा वृणुत इन्दुम् यस्येदन्धीराः पुनन्ति कवयो ब्रह्माणमेतन्त्वा वृणुत इन्दुम् यस्येदन्धीराः पुनन्ति कवयो ब्रह्माणमेतन्त्वा वृणुत इन्दुम् स्थावरं जङ्गमन् स्थावरं जङ्गमन् स्थावरं जङ्गमन् स्थावरं जङ्गमन् स्थावरं जङ्गमन् स्थावरं जङ्गमन् द्यौराकाशन् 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 स्थावरं जङ्गमन् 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 द्यौराकाशन् तन्मे मनः शिवसङ्कल्पमस्तु तन्मे मनः शिवसङ्कल्पमस्तु स्थावरं जङ्गमन् द्यौराकाशन् तन्मे मनः शिवसङ्कल्पमस्तु स्थावरं जङ्गमं द्यौराकाशं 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 तन्मे मनः शिवसङ्कल्पमस्तु यस्येदन्धीराः पुनन्ति कवयो ब्रह्माणमेतन्त्वा वृणुत इन्दुम् स्थावरं जङ्गमं द्यौराकाशं तन्मे मनः शिवसङ्कल्पमस्तु यस्येदन्धीराः पुनन्ति कवयो ब्रह्माणमेतन्त्वा वृणुत इन्दुम् स्थावरं जङ्गमं द्यौराकाशं तन्मे मनः शिवसङ्कल्पमस्तु यस्येदन्धीराः पुनन्ति कवयो ब्रह्माणमेतन्त्वा वृणुत इन्दुम् स्थावरं जङ्गमं द्यौराकाशं तन्मे मनः शिवसङ्कल्पमस्तु परात् परतरं ब्रह्म परात् परतरं ब्रह्म परात् परतरं ब्रह्म परात् परतरं ब्रह्म परात्
परतरं ब्रह्म परात् परतरं ब्रह्म तत्परात् परतो हरिः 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 परात् परतरं ब्रह्म परात् परतरं ब्रह्म तत्परात् परतो हरिः तत्परात् परतो हरिः परात् परतरं ब्रह्म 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 तत्परात् परतो हरिः यत्परात् परतोऽधीशन् यत्परात् परतोऽधीशन् यत्परात् परतोऽधीशन् यत्परात् परतोऽधीशन् यत्परात् परतोऽधीशन् यत्परात् परतोऽधीशन् तन्मे मनः शिवसङ्कल्पमस्तु तन्मे मनः शिवसङ्कल्पमस्तु यत्परात् परतोऽधीशन् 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 तन्मे मनः शिवसङ्कल्पमस्तु
यत्परात् परतोऽधीशं तन्मे मनः शिवसङ्कल्पमस्तु यत्परात् परतोऽधीशं तन्मे मनः शिवसङ्कल्पमस्तु यत्परात् परतोऽधीशं तन्मे मनः शिवसङ्कल्पमस्तु यत्परात् परतोऽधीशं तन्मे मनः शिवसङ्कल्पमस्तु यत्परात् परतोऽधीशं तन्मे मनः शिवसङ्कल्पमस्तु यत्परात् परतोऽधीशं तन्मे मनः शिवसङ्कल्पमस्तु यत्परात् परतोऽधीशं तन्मे मनः शिवसङ्कल्पमस्तु यत्परात् परतोऽधीशं तन्मे मनः शिवसङ्कल्पमस्तु यत्परात् परतोऽधीशं तन्मे मनः शिवसङ्कल्पमस्तु परात् परतरं ब्रह्म तत्परात् परतो हरिः यत्परात् परतोऽधीशं तन्मे मनः शिवसङ्कल्पमस्तु परात् परतरं ब्रह्म तत्परात् परतो हरिः यत्परात् परतोऽधीशं तन्मे मनः शिवसङ्कल्पमस्तु परात् परतरं ब्रह्म तत्परात् परतो हरिः यत्परात् परतोऽधीशं तन्मे मनः शिवसङ्कल्पमस्तु परात् परतरं चैव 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 तत्पराच्चैव यत्परम् तत्पराच्चैव यत्परम् तत्पराच्चैव यत्परम् तत्पराच्चैव यत्परम् तत्पराच्चैव यत्परम् तत्पराच्चैव यत्परम् परात् परतरं चैव परात् परतरं चैव तत्पराच्चैव यत्परम् तत्पराच्चैव यत्परम् परात् परतरं चैव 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 तत्पराच्चैव यत्परम् यत्परात् परतो ज्ञेयम्
यत्परात् परतो ज्ञेयन् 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 तन्मे मनः शिवसङ्कल्पमस्तु तन्मे मनः शिवसङ्कल्पमस्तु यत्परात् परतो ज्ञेयं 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 तन्मे मनः शिवसङ्कल्पमस्तु परात् परतरं चैव तत्परात् चैव यत्परम् यत्परात् परतो ज्ञेयं तन्मे मनः शिवसङ्कल्पमस्तु परात् परतरं चैव तत्परात् चैव यत्परम् यत्परात् परतो ज्ञेयं तन्मे मनः शिवसङ्कल्पमस्तु परात् परतरं चैव तत्परात् चैव यत्परम् यत्परात् परतो ज्ञेयं तन्मे मनः शिवसङ्कल्पमस्तु यस्येदन्धीराः पुनन्ति कवयो ब्रह्माणमेतं त्वावृणुत इन्दुम् स्थावरं जङ्गमं द्यौराकाशं तन्मे मनः शिवसङ्कल्पमस्तु परात् परतरं ब्रह्म तत्परात् परतो हरिः यत्परात् परतो धीशं तन्मे मनः शिवसङ्कल्पमस्तु परात् परतरं चैव तत्परात् चैव यत्परम् यत्परात् परतो ज्ञेयं तन्मे मनः शिवसङ्कल्पमस्तु यस्येदन्धीराः पुनन्ति कवयो ब्रह्माणमेतं त्वावृणुत इन्दुम् स्थावरं जङ्गमं द्यौराकाशं तन्मे मनः शिवसङ्कल्पमस्तु परात् परतरं ब्रह्म तत्परात् परतो हरिः यत्परात् परतो धीशं तन्मे मनः शिवसङ्कल्पमस्तु परात् परतरं चैव तत्परात् चैव यत्परम् यत्परात् परतो ज्ञेयं तन्मे मनः शिवसङ्कल्पमस्तु यस्येदन्धीराः पुनन्ति कवयो ब्रह्माणमेतं त्वावृणुत इन्दुम्
स्थावरं जङ्गमं द्यौराकाशं तन्मे मनः शिवसङ्कल्पमस्तु परात् परतरं ब्रह्म तत्परात् परतो हरिः यत्परात् परतोऽधीशं तन्मे मनः शिवसङ्कल्पमस्तु परात् परतरं चैव तत्परात् चैव यत्परम् यत्परात् परतो ज्ञेयं तन्मे मनः शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भविष्यत् परिगृहीतममृतेन सर्वम् येन यज्ञस्त्रायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माणि प्रचरन्ति धीरा यतो वाचा मनसा चारुयन्ति यत् सम्मितं मनः सञ्चरन्ति तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपसो मनीषिणो यज्ञे कृण्वन्ति विदथेषु धीराः यदपूर्वं यक्षमन्तं प्रजानान् तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुदचेतो धृतिश्च यज्ज्योतिरन्तरमृतं प्रजासो यस्मान्न ऋते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु शुशारविरष्टानि वयं मनुष्यान्मे नियुते पशुभिर्वाजिनीवान् प्रविष्टे यदचरय्यविष्टं तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् ऋचस्तामययोगुंसि यस्मिन् प्रतिष्ठा रशनाभाविभारा आह यस्मिकश्चित्तगुं सर्वमोतं प्रजानान् तन्मे मनः शिवसङ्कल्पमस्तु यदत्र षष्ठन्द्रिशतगुं सुवेजै यज्ञस्य गृह्यन्नवनावमाय्यम् दश पञ्च त्रिगुंशते यत्परं तन्मे मनः शिवसङ्कल्पमस्तु यज्जाग्रतो दूरमुदयितु सर्वं तत्सुप्तश्च तथैवेति दूरङ्गमं ज्योतिषां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु येनेनो विश्वं जगतो बभूव ये देवापि महतो जातवेदाः तदेवाग्निस्तद्वायुस्तत्सूर्यस्तदु चन्द्रमास्तन्मे मनः शिवसङ्कल्पमस्तु येन द्यौः पृथिवी चान्तरिक्षं च ये पर्वताः प्रदिशो दिशश्च येनेदं जगद्व्याप्तं प्रजानान् तन्मे मनः शिवसङ्कल्पमस्तु ये मनोहृदयं ये च देवा ये दिव्या आपो ये सूर्यरश्मिः ते श्रोत्रे चक्षुषी सञ्चरन्तं तन्मे मनः शिवसङ्कल्पमस्तु अचिन्त्यं च प्रमेयं च व्यक्तपरं च यत् सूक्ष्मात् सूक्ष्मतरं ज्ञेयं तन्मे मनः शिवसङ्कल्पमस्तु एका च दश च शतं च सहस्रं चायुतं च नियुतं च प्रयुतं चार्बुदं च नैर्बुदं च तन्मे मनः शिवसङ्कल्पमस्तु ये पञ्च पञ्चादश शतकं सहस्रमयुतं निर्बुदं च ते अग्निचित्तेष्टकास्तागुं शरीरं तन्मे मनः शिवसङ्कल्पमस्तु वेदाहमेदं पुरुषं महान्तमादित्यवर्णं तमसः परस्तात् यस्य योनिं परिपश्यन्ति धीरास्तन्मे मनः शिवसङ्कल्पमस्तु यस्येदं धीराः पुनन्ति कवयो ब्रह्माणमेतं त्वावृणुत इन्दुम् स्थावरं जङ्गमं द्यौराकाशं तन्मे मनः शिवसङ्कल्पमस्तु परात् परतरं ब्रह्म तत्परात् परतो हरिः यत्परात् परतोऽधीशं तन्मे मनः शिवसङ्कल्पमस्तु परात् परतरं चैव तत्परात् चैव यत्परम् यत्परात् परतो ज्ञेयं तन्मे मनः शिवसङ्कल्पमस्तु येन
येनेदं भूतं भुवनं भविष्यत् परिगृहीतममृतेन सर्वम् येन यज्ञस्त्रायते सप्तहोता तन्मे मनः शिव संकल्पमस्तु येन कर्माणि प्रचरन्ति धीरा यतो वाचा मनसा चारुयन्ति यत्संवितं मनः सञ्चरन्ति तन्मे मनः शिव संकल्पमस्तु येन कर्माण्यपसो मनीषिणो यज्ञे कृण्वन्ति विततेषु धीराः यदपूर्वं यक्षमन्तं प्रजानां तन्मे मनः शिव संकल्पमस्तु यत्प्रज्ञानमुत चेतो धृतिश्च यज्ज्योतिरन्तरमृतं प्रजासु यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिव संकल्पमस्तु तुषारतिरश्वानि वयं मनुष्यान् मेलियुते पशुभिर्वाजिनीवान् हृत्प्रविष्टं यदचरं यविष्ठं तन्मे मनः शिव संकल्पमस्तु यस्मिन् ऋचः सामयजो गुंषि यस्मिन् प्रतिष्ठा रशनाभाविभारा यस्मिग्गश्चित्तगं सर्वमोतं प्रजानां तन्मे मनः शिव संकल्पमस्तु यदत्र षष्ठं त्रिशतगुं सुवीर्यै यज्ञस्य गुह्यन्नवनावमाय्यम् दश पञ्च त्रिगुंशतं यत्परं तन्मे मनः शिव संकल्पमस्तु यज्जाग्रतो दूरमुदयितु सर्वं तत्सुप्तस्य तथैवेति दूरङ्गमं ज्योतिषां ज्योतिरेकं तन्मे मनः शिव संकल्पमस्तु येनेदौ विश्वं जगतो बभूव ये देवापि महतो जातवेदाः तदेवाग्निस्तद्वायुस्तत्सूर्यस्तदु चन्द्रमाः तन्मे मनः शिव संकल्पमस्तु ये नद्यो पृथिवी चान्तरिक्षं च ये पर्वता प्रदिशो दिशश्च येनेदं जगत्व्याप्तं प्रजानां तन्मे मनः शिव संकल्पमस्तु ये मनोहृदये ये च देवा ये दिव्या आपो ये सूर्यरश्मिः ते श्रोत्रे चक्षुषे सञ्चरन्तं तन्मे मनः शिव संकल्पमस्तु अचिन्त्यं च प्रमेयं च व्यक्ताव्यक्तपरं च यत् सूक्ष्मात् सूक्ष्मतरं ज्ञेयं तन्मे मनः शिव संकल्पमस्तु एका च दश च शतं च सहस्रं चायुतं च नियुतं च प्रयुतं चार्बुदं च निर्बुदं च तन्मे मनः शिव संकल्पमस्तु ये पञ्च पञ्चादश शतगुं सहस्रमयुतं निर्बुदं च ते अग्निचित्तेष्टकास्तागं शरीरं तन्मे मनः शिव संकल्पमस्तु वेदाहमेतं पुरुषं महान्तमादित्यवर्णं तमसः परस्तात् यस्य योनिं परिपश्यन्ति धीरास्तन्मे मनः शिव संकल्पमस्तु यस्येदन्धीराः पुनन्ति कवयो ब्रह्माणमेतन्त्वावृणुत इन्दुम् स्थावरं जङ्गमं द्यौराकाशं तन्मे मनः शिव संकल्पमस्तु परात् परतरं ब्रह्म तत्परात् परतो हरिः यत्परात् परतो धीशं तन्मे मनः शिव संकल्पमस्तु परात् परतरं चैव तत्परात् चैव यत्परम् यत्परात् परतो ज्ञेयं तन्मे मनः शिव संकल्पमस्तु येनेदं भूतं भुवनं भविष्यत् परिगृहीतममृतेन सर्वम् येन यज्ञस्त्रायते सप्तहोता तन्मे मनः शिव संकल्पमस्तु तेन कर्माणि प्रचरन्ति धीरा यतो वाचा मनसा चारुयन्ति यत्संवितं मनः सञ्चरन्ति तन्मे मनः शिव संकल्पमस्तु येन कर्माण्यपसो मनीषिणो यज्ञे कृण्वन्ति विदतेषु धीराः
यदपूर्वै यक्षमन्तम् प्रजानाम् तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुदचेतो धृतिश्च यज्ज्योतिरन्तरमृतम् प्रजासु यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु तुषारभिरश्वानि वयम् मनुष्यान्मे नियुते पशुभिर्वायिनीवान् प्रविष्टै यदचरै यविष्ठन् तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् ऋचः सामयजुगुंसि यस्मिन् प्रतिष्ठा रशनाभाविभारा आह यस्मिज्ञश्चित्तकम् सर्वमोतम् प्रजानाम् तन्मे मनः शिवसङ्कल्पमस्तु यदत्र षष्ठम् त्रिशतकम् सुवीर्यै यज्ञस्य गुह्यन्नवनावमायेयम् दश पञ्च त्रिपुंशतै यत्पठन् तन्मे मनः शिवसङ्कल्पमस्तु यज्जाग्रतो दूरमुदयितु सर्वम् तत्सुप्तस्य तथैवेति दूरङ्गमम् ज्योतिषाम् ज्योतिरेकम् तन्मे मनः शिवसङ्कल्पमस्तु येनेनो विश्वम् जगतो बभूव ये देवापि महतो जातवेदाः तदेवाग्निस्तद्वायुस्तत्सूर्यस्तदु चन्द्रमास्तन्मे मनः शिवसङ्कल्पमस्तु ये नद्यो पृथिवी चान्तरिक्षम् च ये पर्वताः प्रदिशो दिशश्च येनेदम् जगत्व्याप्तम् प्रजानाम् तन्मे मनः शिवसङ्कल्पमस्तु ये मनोहृदये ये च देवा ये दिव्या आपो ये सूर्यरश्मिः ते श्रोत्रे चक्षुषे सञ्चरन्तम् तन्मे मनः शिवसङ्कल्पमस्तु अचिन्त्यम् च प्रमेयम् च व्यक्ताव्यक्तपरम् च यत् सूक्ष्मात् सूक्ष्मतरम् ज्ञेयम् तन्मे मनः शिवसङ्कल्पमस्तु एका च दश च शतम् च सहस्रम् चायुतम् च नियुतम् च प्रयुतम् चार्बुदम् च न्यर्बुदम् च तन्मे मनः शिवसङ्कल्पमस्तु ये पञ्च पञ्चादश शतकम् सहस्रमयुतम् न्यर्बुदम् च ते अग्निचित्तेष्टकास्तागुम् शरीरम् तन्मे मनः शिवसङ्कल्पमस्तु वेदाहमेदम् पुरुषम् महान्तमादित्यवर्णम् तमसः परस्तात् यस्य योनिम् परिपश्यन्ति धीरास्तन्मे मनः शिवसङ्कल्पमस्तु यस्येदम् धीराः पुनन्ति कवयो ब्रह्माणमेतम् त्वा वृणुत इन्दुम् स्थावरम् जङ्गमम् द्यौराकाशम् तन्मे मनः शिवसङ्कल्पमस्तु परात् परतरम् ब्रह्म तत्परात् परतो हरिः यत्परात् परतो धीशम् तन्मे मनः शिवसङ्कल्पमस्तु परात् परतरम् चैव तत्परात् चैव यत्परम् यत्परात् परतो ज्ञेयम् तन्मे मनः शिवसङ्कल्पमस्तु